जय जय श्री राधे। आप सभी मित्रों को राधे राधे। आज की इस वीडियो में मैं आप लोगों को माँ भगवती के पावन श्लोक बता रहा हूँ। इन श्लोकों को नित्य गाने से, इन श्लोकों का नित्य वाचन करने से माँ भगवती अत्यंत प्रसन्न होती हैं और हमारी हर मनोकामना को पूर्ण करती हैं। तो आइए प्रारंभ कर रहा हूँ। मेरे साथ इन श्लोकों को आप भी श्रवण करें। सर्वरूपमयी देवी सर्वं देवी मयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं। विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् हस्तैश्चक्रगदासिखेटविशिखाश्चापं गुणं तर्जनी बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। सिंहस्था शशिशेखरा मरकतप्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला। खड्गं चक्रिगदेषु चाप परिघाञ्छूलं भुषुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम्। शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां। घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभां। गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि।
दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकार करणाय सदार्द चित्ता मेधासी देवी विदिताखिल शास्त्र सारा दुर्गासी दुर्ग भवसागर नौर संगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलीकृत प्रतिष्ठा विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासि खेटविशिखाश्चापं गुणं तर्जनीम् बिभ्राणामनलात्मिकां शशिधराम् दुर्गां त्रिनेत्रां भजे सिंहस्था शशिशेखरा मरकता प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहार कङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रिगदेषु चाप परिघाञ्छूलं भुषुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतिं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महा
लक्ष्मीं सरोजस्थितां। घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभाम्। गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थेः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा। श्रीः कैटभारिहृदये ककृताधिवासा। गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा। विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं। विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः। पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं। तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। सर्वरूपमयी देवी सर्वं देवीमयं जगत्। अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं। विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम्। कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम्। हस्तैश्चक्रगदासि खेटविशिखाश्चापं गुणं तर्जनीम्। बिभ्राणामनलात्मिकां शशिधराम्। दुर्गां त्रिनेत्रां भजे। सिंहस्था शशिशेखरा मरकतप्रख्यैश्चतुर्भिर्भुजैः। शङ्खं चक्रधनुः शराश्च दधती नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा। दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला। खड्गं चक्रगदेषु चाप परिघाञ्छूलं भुशुण्डिं शिरः। शङ्खं सन्दधतीं करैस्त्रिनयनां
सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम् दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम् सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासि खेटविशिखाश्चापं गुणं तर्जनीम् बिभ्राणामनलात्मिकां शशिधराम्
दुर्गां त्रिनेत्रां भजे। सिंहस्था शशिशेखरा मरकता प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला। खड्गं चक्रिगदेषु चाप परिघाञ्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम्। नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम्। शूलं पाशसुदर्शने च दधतिं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां। घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा। गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा। श्रीः कैटभारि हृदये ककृताधिवासा। गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा। विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं। विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः। पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार
सागरस्य कुलोद्भवा सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिखाश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे सिंहस्था शशिशेखरा मरकतप्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रिगदेषु चाप परिघाञ्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतिं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता मेधासि देवी विदिताखिलशास्त्रसारा
दुर्गासि दुर्ग भवसागर नौर संगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलीकृता प्रतिष्ठा विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासि खेटविशिखाश्चापं गुणं तर्जनीम् बिभ्राणामनलात्मिकां शशिधराम् दुर्गां त्रिनेत्रां भजे सिंहस्था शशिशेखरा मरकता प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रिगदेषु चाप परिघाञ्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम् दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम् सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा
गौरी देह समुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकार करणाय सदार्धचित्ता मेधासि देवी विदिताखिल शास्त्र सारा दुर्गासि दुर्ग भवसागर नौर संगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासि खेटविशिखाश्चापं गुणं तर्जनीम् बिभ्राणामनलात्मिकां शशिधराम् दुर्गां त्रिनेत्रां भजे सिंहस्था शशिशेखरा मरकता प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहार कङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रगदेषु चाप परिघाञ्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं
कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम् दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननाम् सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा विश्वेश्वरी त्वं परपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवा सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासि खेटविशिखाश्चापं गुणं तर्जनीम् बिभ्राणामनलात्मिकां शशिधराम् दुर्गां त्रिनेत्रां भजे सिंहस्था शशिशेखरा मरकता प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधती
नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रिगदेषु चाप परिघाञ्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करे स्त्रीनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवा सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां
नमामि परमेश्वरी विद्युद्याम समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिखाश्चापं गुणं तर्जनी बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। सिंहस्था शशिशेखरा मरकता प्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रिगदेषु चाप परिघां शूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुशले चक्रां धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा श्रीः कैटभारि हृदये ककृताधिवासा गौरी त्वमेव शशिमौलीकृता प्रतिष्ठा
विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवां सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीं विद्युद्यां समप्रभां मृगपतिस्कन्धस्थितां भीषणाम् कन्याभिः करवालखेटविलसद् धस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिखाश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधराम् दुर्गां त्रिनेत्रां भजे सिंहस्था शशिशेखरा मरकतप्रख्यैश्चतुर्भिर्भुजैः शङ्खं चक्रधनुः शराश्च दधति नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत् काञ्चीरणनूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला खड्गं चक्रिगदेषु चापपरिघाञ्छूलं भुशुण्डिं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुशले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चेतांशुतुल्यप्रभा गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वती मनोभजे शुम्भादिदैत्यार्दिनी
दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा। श्रीः कैटभारि हृदये ककृताधिवासा। गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा। विश्वेश्वरी त्वं परपासि विश्वं विश्वात्मिका धारयसीति विश्वं। विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः। पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं। तारिणीं दुर्गसंसार सागरस्य कुलोद्भवा।